कण्ठतनयश्रीश्रीकरश्रीदलार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले गजाननगणाधीश द्विजराजविभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते नशाष्टवाच्य नाशाय रोगाटविकुठारिणि घृणापालितलोकाय वनानां पतये नमः धियं प्रयच्छते तुभ्यमीप्सिताद्धप्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं शूनां पतये नमः तटित्कोटिप्रतीकाशा तन्वे तनवे तपस्वि ध्यायिने तुभ्यं सेनानिभ्यश्च वो नमः ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता नैकरूपाय महते मुष्णतां पतये नमः नगजाबरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यौ सुम्रडीखाय मीढुषे महापातकसङ्घाता तमहारणभयापहा स्वदीयकृपया देव सर्वानवयजामहे नवार्णरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या ये तेषां तुष्टो भवगणाधिप श्रीकण्ठतनयश्रीश्रीकरश्रीदलार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले गजाननगणाधीश द्विजराजविभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते नशाष्टवाच्य नाशाय रोगाटविकुठारिणि घृणापालितलोकाय वनानां पतये नमः धियं प्रयच्छते तुभ्यमीप्सिताद्धप्रदायिनि दीप्तभूषणभूषाय दिशां च पतये नमः पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं शूनां पतये नमः तटित्कोटिप्रतीकाशा तनवे विश्वसाक्षिणे तपस्विध्यायिने तुभ्यं सेनानिभ्यश्च भो नमः ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता नैकरूपाय महते मुष्णतां पतये नमः नगजाबरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यौ सुम्रडीखाय मीढुषे महापातकसङ्घाता तमःरणभयापहा त्वदीयकृपया देव सर्वानवयजामहे नवार्णरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति तेषां तुष्टो भवगणाधिप श्रीकण्ठतनयश्रीश्रीकरश्रीदलार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले गजाननगणाधीश द्विजराजविभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते नशाष्टवाच्य नाशाय रोगाटविकुठारिणि घृणापालितलोकाय वनानां पतये नमः धियं प्रयच्छते तुभ्यमीप्सिताद्ध दीप्तभूषणभूषाय दिशां च पतये नमः पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं शूनां पतये नमः तटित्कोटिप्रतीकाशा तन्वे विश्वसाक्षिणे तपस्वि ध्यायिने तुभ्यं सेनानिभ्यश्च वो नमः ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता नैकरूपाय महते मुष्णतां पतये नमः नगजाबरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यौ सुम्रडीखाय मीढुषे महापातकसङ्घाता तमहारणभयापहा पया देव सर्वानवयजामहे नवार्नरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति एतेषां तुष्टो भवगणाधिप श्रीकण्ठतनयश्रीश्रीकरश्रीदलार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले गजाननगणाधीश द्विजराजविभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते नशाष्टवाच्य नाशाय रोगाटविकुठारिणि घृणापालितलोकाय वनानां पतये नमः धियं प्रयच्छते तुभ्यमीप्सिताद्धप्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं शूनां पतये नमः तटित्कोटिप्रतीकाशा तन्वे तनवे तपस्वि ध्यायिने तुभ्यं सेनानिभ्यश्च वो नमः ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता नैकरूपाय महते मुष्णतां पतये नमः नगजाबरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यौ सुम्रडीखाय मीढुषे महापातकसङ्घाता तमहारणभयापहा स्वदीयकृपया देव सर्वानवयजामहे नवार्णरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति तुष्टो भवगणाधिप श्रीकण्ठतनयश्रीश्रीकरश्रीदलार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले गजाननगणाधीश द्विजराजविभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते नशाष्टवाच्य नाशाय रोगाटविकुठारिणि घृणापालितलोकाय वनानां पतये नमः धियं प्रयच्छते तुभ्यमीप्सिताद्धप्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं शूनां पतये नमः तटित्कोटिप्रतीकाशा तनवे विश्वसाक्षिणे तपस्वि तुभ्यं सेनानिभ्यश्च वो नमः ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता नैकरूपाय महते मुष्णतां पतये नमः नगजाबरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यौ सुम्रणीखाय मीढुषे महापातकसङ्घाता तमःरणभयापहा त्वदीयकृपया देव सर्वानवयजामहे नवार्णरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति तुष्टो भवगणाधिप श्रीकण्ठतनयश्रीश्रीकरश्रीदलार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले गजाननगणाधीश द्विजराजविभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पति नाष्टवाच्य नाशाय रोगाटविकुठारिणि घृणापालितलोकाय वनानां पतये नमः धियं प्रयच्छते तुभ्यमीप्सिताद्धप्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं शूनां पतये नमः कटित्कोटिप्रतीकाश तनवे विश्वसाक्षिणे तपस्विध्यायिने तुभ्यं सेनानिभ्यश्च भो नमः ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता नैकरूपाय महते मुष्णतां पतये नमः नगजाबरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यौ सुम्रडीखाय मीढुषे महापातकसङ्घाता तमहारणभयापहा पया देव सर्वानवयजामहे नवार्नरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति एतेषां तुष्टो भवगणाधिप श्रीकण्ठतनयश्रीश्रीकरश्रीदलार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले गजाननगणाधीश द्विजराजविभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते नशाष्टवाच्य नाशाय रोगाटविकुठारिणि घृणापालितलोकाय वनानां पतये नमः धियं प्रयच्छते तुभ्यमीप्सिताद्ध दीप्तभूषणभूषाय दिशां च पतये नमः पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं शूनां पतये नमः तटित्कोटिप्रतीकाश तनवे विश्वसाक्षिणे तपस्वि तुभ्यं सेनानिभ्यश्च वो नमः ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता नैकरूपाय महते मुष्णतां पतये नमः नगजाबरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यौ सुम्रणीखाय मीढुषे महापातकसङ्घाता तमःरणभयापहा त्वदीयकृपया देव सर्वानवयजामहे नवार्णरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति एतेषां तुष्टो भवगणाधिप इति श्रीमहागणपतिनवान्न वेदपादस्तवं सम्पूर्णम्